श्री श्रीबालात्रिपुरसुन्दरी अष्टोत्तरशतनामावळि ॐ कल्याण्ये नमः ॐ त्रिपुरायै नमः ॐ बालायै नमः ॐ मायायै नमः ॐ त्रिपुरसुन्दर्यै नमः ॐ सुन्दर्यै नमः ॐ सौभाग्यवत्यै नमः ॐ क्लींकार्यै नमः ॐ मङ्गलाय नमः ॐ ह्रीङ्कार्यै नमः ॐ स्कन्दजनन्यै नमः ॐ परायै नमः ॐ पञ्चदशाक्षर्यै नमः ॐ त्रिलोक्यै नमः ॐ मोहनाधीय नमः ॐ सर्वेश्वर्यै नमः ॐ सर्वरूपिण्यै नमः क्षोभिण्यै नमः ॐ पूर्णायै नमः ॐ नवमुद्रेश्वर्यै नमः ॐ शिवायै नमः ॐ अनङ्गकुसुमायै नमः ॐ ख्यातायै नमः ॐ अनङ्गायै नमः ॐ भुवनेश्वर्यै नमः ॐ जप्यायै नमः ॐ स्तव्यायै नमः ॐ श्रुत्यै नमः ॐ नित्यायै नमः ॐ नित्यक्लिन्नायै नमः ॐ अमृतोद्भवायै नमः ॐ मोहजनन्यै नमः ॐ परमायै नमः ॐ आनन्दायै नमः ॐ कामेश्यै नमः ॐ शरण्यायै नमः ॐ पद्कलायै नमः ॐ कलावत्यै नमः ॐ भगवत्यै नमः ॐ पद्मरागकिरीटिन्यै नमः ॐ सौगन्धिन्यै नमः ॐ सरिद्वेण्यै नमः ॐ मन्त्रिण्यै नमः ॐ मन्त्ररूपिण्यै नमः ॐ तत्त्वत्रय्यै नमः ॐ तत्त्वमयै नमः ॐ सिद्धाय नमः ॐ त्रिपुरवासिन्यै नमः ॐ श्रियै नमः ॐ मध्यै नमः ॐ महादेव्यै नमः ॐ कौलिन्यै नमः ॐ परदेवतायै नमः ॐ कैवल्यरेखायै नमः ॐ वसिन्यै नमः ॐ सर्वेश्वर्यै नमः ॐ सर्वमातृकायै नमः ॐ विष्णुस्वश्रेयसे नमः ॐ देवमात्रे नमः ॐ सर्वसम्पत्प्रदायिन्यै नमः ॐ किङ्कर्यै नमः ॐ मात्रे नमः ॐ गीर्वाण्यै नमः ॐ सुरापानामोदिन्यै नमः ॐ आधारायै नमः ॐ हितपत्नीकायै नमः ॐ स्वाधिष्ठानसमाश्रयायै नमः ॐ अनाहताब्जनिलयाय नमः ॐ मणिपूरसमाश्रयायै नमः ॐ आज्ञायै नमः ॐ पद्मासनासीनायै नमः ॐ विशुद्धस्थलसंस्थितायै नमः ॐ अष्टत्रिंशत्कलामूर्त्यै नमः ॐ सुषुम्नायै नमः ॐ चारुमध्यमायै नमः ॐ योगेश्वर्यै नमः ॐ मुनिद्येयायै नमः ॐ परब्रह्मस्वरूपिण्यै नमः ॐ चतुर्भुजायै नमः ॐ चन्द्रचूडायै नमः ॐ पुराणागमरूपिण्यै नमः ॐकाराराधये नमः ॐ महाविद्यायै नमः ॐ पञ्चप्रणवरूपिण्यै नमः ॐ भूतेश्वर्यै नमः ॐ भूतमय्यै नमः ॐ पञ्चासद्वर्णरूपिण्यै नमः ॐ षोडसंन्यासमहाभूषायै नमः ॐ कामाक्ष्यै नमः दशमातृकायै नमः ॐ आधारशक्त्यै नमः ॐ तरुण्यै नमः ॐ लक्ष्म्यै नमः ॐ त्रिपुरभैरव्यै नमः ॐ शाम्भव्यै नमः ॐ सच्चिदानन्दायै नमः ॐ सच्चिदानन्दरूपिण्यै नमः ॐ माङ्गल्यदायिन्यै नमः ॐ मान्यायै नमः ॐ सर्वमङ्गलकारिण्यै नमः ॐ भोगलक्ष्म्यै नमः ॐ भोगलक्ष्म्यै नमः ॐ राज्यलक्ष्म्यै नमः ॐ त्रिकोणगायै नमः ॐ सर्वसौभाग्यसम्पन्नायै नमः ॐ सर्वसम्पत्तिदायिन्यै नमः नवकोणपुरावासाय नमः ॐ बिन्दुत्रयसमन्वितायै नमः ॐ श्रीबालात्रिपुरसुन्दरी समाप्तम्